नमस्ते वार्ता संस्कृतं प्रति स्वागतम् ईमत्र रेश्मा अधो प्रमुखाः वार्ताः प्रवासी जनानां प्रत्यागमनाय युद्धनावात्रयं भारत नावासेनया सज्जीकृतम् त्वरितकाले सप्तशतोत्तर एकसहस्र जनान् प्रत्यानेतुं शक्यते इति नावासेनया सूचितम् कोरोना अनुसंक्रमणस्य भागतः असमस्य भाजा सर्वकारः वार्ताहरेभ्यः अभिरक्षणं प्रकल्पितम् अशेषे विषये कोरोना अनुसंक्रमणेन एकादश सहस्रोत्तर लक्षद्वय जनाः मृताः अभवन् एवं च पञ्चषष्टि सहस्रोत्तर त्रिंशत् लक्ष जनाः रोगग्रस्ताः अभवन् चतुर्विंशति होरावधौ चतुर्सहस्र जनाः मृत्युं गताः तदा षट्षष्टि सहस्रक संख्यात्मकेभ्यः नूतनया रोगबाधा च स्थिरीकृता सैलरी चलेंज विषये केरल सर्वकारोपरि रूक्ष विमर्शनं कृत्वा शीर्ष न्यायालयम् गृहीत धनानी कदम व्ययीकुर्वन्ति इति विषये व्यक्तता नास्ति कर्मकराणां वेतनं तेषाम् अधिकारः वर्तते सर्वकार विज्ञप्तिः संविधानलङ्घनमिति शीर्ष न्यायालयेन सूचितम् अद्य शङ्करस्य जन्मदिनं गुरुपरम्पराये समादरः कृत्वा भारतम् आदिशङ्करस्य जन्मभूमौ कालड्यां जन्मदिनसमाचरणस्य भागतया भविष्यमान पूजा कार्यक्रमेभ्यः ऋणद्धिः वर्तते सन्यासी समूहे ही समाचरण महापरिक्रमणं संचाररोधः प्रकल्पितः इतिदः न भविष्यति पल्घर स्थाने हिंदू सन्यासी जनानां हत्यां कृत प्रक्रमे वीएचपी संस्था विरोध दिवसः आचरति अशेषे भारते हैन्दवाः एकदिवस उपवासः कृत्वा विरोधः करणीयः इति वीएचपी संस्थया सूचितम् अन्वेषणकार्याणां सुष्ठुः सञ्चालनाय राष्ट्रपतिः रामनाथ कोविन्दः महाशयः विभिन्न राज्येषु विद्यमान राज्यपालेभ्यः याचिकाः प्रदास्यति इति वीएचपी नेतृजनाः सूचितवन्तः वायुमण्डल प्रदूषणकारणात् ओसोन् मण्डले सञ्जातद्वारः निवारितः इति वैज्ञानिकैः सूचितम् कोरोना प्रतिरक्षणभागतया अशेषे विषये प्रकल्पित सञ्चाररोधस्य परिणतिः भवति ओसोन् द्वारा निवारणमिति वैज्ञानिकाः कथयन्ति वातावरण प्रदूषणेन ओसोन् मण्डले विद्यमान द्वारः निवारितः इति वैज्ञानिकैः सूचितम् आवश्यं लॉकडाउन समाचरिते सहचर्ये ओसोन् मण्डले परिवर्तनानि जातमिति कोपर्निकस् अट्मोस्फियर मॉनिटरिंग सर्विस इति संस्थया सूचितम् मार्च तः एप्रिल विंशति दिनांक पर्यन्तं प्रवृत्त निरीक्षणे ओसोन् द्वारस्य निवारणं पर्यदृष्टम् वर्षस्य अस्य प्रारम्भे ओसोन् द्वारः चतुर्विंशति दशांशम् एकलक्ष चतुरश्र किलोमीटर पर्यन्तम् आसीत् निरीक्षणकेन्द्रस्य प्रलेखानां चलनचित्रमपि राष्ट्रान्तरीय माध्यमद्वारा प्रकाशितम् सूर्यस्य अत्यन्त तीक्ष्णतर अल्ट्रावायलेट् इति रश्मिभ्यः प्रतिरक्षणम् ओसोन् मण्डलेन अनेन भवति परन्तु वाहनेभ्यः यन्त्रशालेभ्यः दुरुपयोगः वायुप्रदूषणाय हेतुरभवत् वार्तादलं जनम् पल्घर स्थाने हिंदू सन्यासी जनानां हत्यां कृत प्रक्रमे वीएचपी संस्थया विरोध दिवसः आचरति अशेषे भारते हैन्दवाः एकदिवस उपवासः कृत्वा विरोधः करणीयः इति वीएचपी संस्थया सूचितम् अन्वेषणकार्याणां सुष्ठुः सञ्चालनाय राष्ट्रपति रामनाथ कोविन्दः महाशयः विभिन्न राज्येषु विद्यमान राज्यपालेभ्यः याचिका प्रदास्यति इति वीएचपी नेतृजनाः सूचितवन्तः सैलरी चलेंज विषये केरल सर्वकारोपरि रूक्ष विमर्शनं कृत्वा शीर्ष न्यायालयं गृहीत धनानि कथं व्ययीकुर्वन्ति इति विषये व्यक्तता नास्ति कर्मकराणां वेतनं तेषाम् अधिकारः वर्तते सर्वकार विज्ञप्तिः संविधोल्लङ्घनमिति शीर्ष न्यायालयेन सूचितम् नाडुगाणि सुरंगे वनगजाः विहरन्ति वनगजानां विहारे सति अभिशङ्कायां सन्ति जनाः सञ्चाररोधः प्रकल्पितः इतिदः गजाः वीदिषु समागच्छन्ति नाडुगाणि प्रदेशे सर्वदा गजविहारः भवति मासद्वयात् पूर्वं वह्निना अपघातः प्रवृत्त लोरियाने विद्यमान शर्करां भोक्तुमेव गजाः अत्र आगच्छन्ति लॉकडाउन इत्यतः प्रदेशे अस्मिन् अतिजाग्रता प्रकल्पिता अतः यात्रिकानां न्यूनता अत्र दृश्यते परन्तु अवश्ययात्रां कृतेभ्यः वनगजाः अभिशङ्कां सृजति शर्करा अवकरः विद्यमान लोरियानं प्रदेशात् परिवर्तनीयमिति प्रादेशिकाः परिदेवयन्ति जनवासकेन्द्रेषु तथा आनमरस्थ सीमा प्रदेशे अपि वनगजानां सान्निध्यं भीतिं सृजति प्रदेशस्थ कृषिक्षेत्राणि सर्वाणि वनगजानि नाशनं कुर्वन्ति इति परिदेवयन्ति नाडुगाणि प्रदेशवासी जनाः वार्तादलं जनम् कोरोना रुग्णानां संकेतः बहिरागतः विषये अन्वेषणं करिष्यति इति आरक्षकवरिष्ठः राजस्थान क्राइम रेकॉर्ड ब्यूरो एडीजीपी सुदेश कुमारः अन्वेषणं करिष्यति
കാലേസ്മിൻ ഇടുക്കി ജനപദേ ജനത്രയായ കൊറോണ അണുസംക്രമണം സ്ഥിരീകൃതം ഗതദിന രാത്രോ അണുബാധ സ്ഥിരീകൃത വിഷയേസ്മിൻ അധിക സംശോധനാഹ കരിഷ്യതി ഇതി ജനപദാധികാരി ഉക്തവാൻ अद्वैत वेदांत प्रचारकस्य श्रीमत् आदिशंकराचार्याणां जन्मदिनं भवति अद्य आदिशंकरस्य जन्मभूमौ कालड्यां जन्मदिन समाचरणस्य भागतया भविष्यमान पूजा कार्यक्रमेभ्यः रुणद्धिः वर्तते सन्यासी समूहे हि समाचरन् महापरिक्रमणं संचाररोधः प्रकल्पितः इदिदः न भविष्यति जन्मदिनस्य भागतया आदिशंकर जन्मभूमौ विशिष्ट पूजाः भविष्यति वार्ता संस्कृतमत्र सम्बद्धते अग्रिम वार्ता संस्कृतं श्वः सायं पञ्चवादने अधिक वार्ता दृश्यानां कृते जनम टीवी.com संदर्शयतां शुभं भूयात्।